श्री आदित्य हृदय स्तोत्रम् ततो युद्ध परिश्रांतम् समरे चिंतयास्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य दुष्टुमभ्यागतो रणम् उपागम्या ब्रवीद्रामम् गस्त्यो भगवान् ऋषिः राम नाम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरिन्वस् समरे विजयश्यसि आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनम् जयावहं जपे नित्यं शय्ययं परमं शिवं सर्वमंगल मांगल्यं सर्व पाप प्रणाशनम् चिंता शोक प्रशमन मायुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको होश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो हपांपतिः पितरो वसवः साध्या हास्विनो मरुतो मनुः वायुर्वहिन् प्रजाप्राण ऋतो कर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्ण सदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्व सहस्रार्ची सप्त सप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड अंशुमान् हिरण्यगर्भः शशिर्स्तप्नो भास्करो रविः अग्रिगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋगयजुःषामुपारगः घनवृष्टिरपामित्रो विद्यन्विधिपवङ्गमः आपतिमण्डली मित्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रह ताराणा मधीपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रिये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हर्षव्याय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमो पद्म प्रबोधाय मार्तंडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघाय देवाय ज्योतिसांपतये नमः तृप्तचामीकराभाय वहन्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाश्यत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तत्येष वर्षत्येष गभस्तभिः एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः एष एवाग्रिहोत्रं च फलं चैवाग्रिहोत्रिणां वेदाश्रितवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत् सुकृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूज्यश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एव मुक्त्वा तदागतस्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामाश सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष जपत्वा तु परं हर्षं वाप्तवान् तिराचम्य सुचिरभूत्वा धनुरादाय वीर्यवान्
रावणं पेक्ष्य हष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवत् ततो युद्ध परिश्रांतं समरे चिन्तयास्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य दुष्टुमभ्यागतो रणं उपागम्या ब्रवीद्रामं गस्त्यो भगवान् ऋषिः राम नाम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरिन्वस् समरे विजयश्यसि आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनं जयावहं जपे नित्यं शय्ययं परमं शिवं सर्वमंगलमांगल्यं सर्वपाप प्रणाशनं चिंता शोक प्रशमन मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको होश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो हपाम्पतिः पितरो वसवः साध्या हास्विनो मरुतो मनुः वायुर्वहिन् प्रजाप्राण ऋतो कर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वु सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड अंशुमान् हिरण्यगर्भः शशिर्स्तप्नो भास्करो रविः अग्रिगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनातस्तमो भेदी ऋगयजुहुषामुपारगः घनवृष्टिरपामित्रो विद्यन्विधिपवङ्गमः आपतिमण्डलीमित्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रह ताराणा मधीपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रिये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हर्षव्याय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमो पद्म प्रबोधाय मार्तंडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघाय देवाय ज्योतिसाम्पतये नमः तृप्तचामीकराभाय वहन्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाश्यत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तत्येष वर्षत्येष गभस्तभिः एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः एष एवाग्रिहोत्रं च फलं चैवाग्रिहोत्रिणां वेदाश्रितवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत् सुकृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूज्यश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागतस्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामाश सुप्रीतो राघवः प्रियतात्मवान्
आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षं वाप्तवान् तिराचम्य सुचिर भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् ततो युद्ध परिश्रान्तं समरे चिन्तयास्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य दुष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामं गस्त्यो भगवान् ऋषिः रामनाम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरिन्वस् समरे विजयश्चि आदित्यहृदयं पुण्यं सर्वशत्रु विनाशनं जयावहं जपे नित्यं शय्ययं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन् मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको होश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो हपाम्पतिः पितरो वसवः साध्या हास्विनो मरुतो मनुः वायुर्वहिन् प्रजाप्राण ऋतो कर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्व सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड अंशुमान् हिरण्यगर्भः शशिर्स्तप्नो भास्करो रविः अग्रिगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनातस्तमो भेदी ऋगयजुहुषामुपारगः घनवृष्टिरपामित्रो विद्यन्विधिपवङ्गमः आपतिमण्डलीमित्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रह ताराणा मधीपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रिये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हर्षव्याय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमो पद्म प्रबोधाय मार्तंडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघाय देवाय ज्योतिसाम्पतये नमः तृप्तचामीकराभाय वहन्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाश्यत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तत्येष वर्षत्येष गभस्तभिः एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः एष एवाग्रिहोत्रं च फलं चैवाग्रिहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत् सुकृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूज्यश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागतस्य जगाम च यथागतम् एतच्छ्रुत्वा महातेजा
नष्ट शोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष जपत्वा तु परं हर्षं वाप्तवान् तिराचम्य सुचिर भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष हष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् ततो युद्ध परिश्रान्तं समरे चिन्तयास्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य दुष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामं गस्त्यो भगवान् ऋषिः रामनाम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरिन्वस् समरे विजयश्यसि आदित्यहृदयं पुण्यं सर्वशत्रु विनाशनं जयावहं जपे नित्यं शय्ययं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन् मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको होश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो हपाम्पतिः पितरो वसवः साध्या हास्विनो मरुतो मनुः वायुर्वहिन् प्रजाप्राण ऋतो कर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्व सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड अंशुमान् हिरण्यगर्भः शशिर्स्तप्नो भास्करो रविः अग्रिगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनातस्तमो भेदी ऋगयजुहुषामुपारगः घनवृष्टिरपामित्रो विद्यन्विधिपवङ्गमः आपतिमण्डलीमित्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रह ताराणा मधीपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रिये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हर्षव्याय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमो पद्म प्रबोधाय मार्तंडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघाय देवाय ज्योतिसाम्पतये नमः तृप्तचामीकराभाय वहन्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाश्यत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तत्येष वर्षत्येष गभस्तभिः एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः एष एवाग्रिहोत्रं च फलं चैवाग्रिहोत्रिणां वेदाश्चकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत् सुकृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूज्यश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि
एव मुक्त्वा तदागतस्यो जगाम च यथागतम्। एतत् श्रुत्वा महातेजा नष्ट शोको भवत्तदा धारयामाश सुप्रीतो राघवः प्रियतात्मवान्। आदित्यं प्रेक्ष जपत्वा तु परं हर्षं वाप्तवान्। तिराचम्य सुचिर भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष हष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। ततो युद्ध परिश्रान्तं समरे चिन्तयास्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतश्च समागम्य दुष्टुमभ्यागतो रणम्। उपागम्य ब्रवीद्रामं गस्त्यो भगवान् ऋषिः। रामनाम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरिन्वस् समरे विजयश्यसि। आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनं जयावहं जपे नित्यं शय्ययं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपाप प्रणाशनं चिंता शोक प्रशमन मायुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको होश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो हपाम्पतिः। पितरो वसवः साध्या हास्विनो मरुतो मनुः। वायुर्वहिन् प्रजाप्राण ऋतो कर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्व सहस्रार्ची सप्त सप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड अंशुमान्। हिरण्यगर्भः शशिर्स्तप्नो भास्करो रविः। अग्रिगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋगयजुःषामुपारगः। घनवृष्टिरपामित्रो विद्यन्विधिपवङ्गमः। आपतिमण्डली मित्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रह ताराणा मधीपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते। नमः पूर्वाय गिरये पश्चिमायाद्रिये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जय भद्राय हर्षव्याय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमो उग्राय वीराय सारंगाय नमो नमः। नमो पद्म प्रबोधाय मार्तंडाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे। भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नघाय देवाय ज्योतिसाम्पतये नमः। तृप्तचामीकराभाय वहन्ये विश्वकर्मणे। नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाश्यत्येष वैभूतं तदेव सृजति प्रभुः। पायत्येष तत्येष वर्षत्येष गभस्तभिः। एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः। एष एवाग्रिहोत्रं च फलं चैवाग्रिहोत्रिणां। वेदास्य कृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत् सुकृच्छेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः। पूज्यश्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत् त्रिगुणितं जपत्वा
युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एव मुक्त्वा तदागतस्यो जगाम च यथागतम्। एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामाश सुप्रीतो राघवः प्रियतात्मवान्। आदित्यं प्रेक्ष जपत्वा तु परं हर्षं वाप्तवान्। तिराचम्य सुचिरभूत्वा धनुरादाय वीर्यवान्। रावणं पेक्ष हष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। ततो युद्ध परिश्रान्तं समरे चिन्तयास्थितं। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतश्च समागम्य दुष्टुमभ्यागतो रणम्। उपागम्य ब्रवीद्रामं गस्त्यो भगवान् ऋषिः। रामनाम महाबाहो शृणु गुह्यं सनातनम्। येन सर्वा नरिन्वस् समरे विजयिष्यसि। आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनम्। जयावहं जपे नित्यं शय्ययं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपाप प्रणाशनम्। चिंता शोक प्रशमन मायुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं। पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको होश तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो हपाम्पतिः। पितरो वसवः साध्या हास्विनो मरुतो मनुः। वायुर्वहिन् प्रजाप्राण ऋतो कर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वु सहस्रार्ची सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड अंशुमान्। हिरण्यगर्भः शशिर्स्तप्नो भास्करो रविः। अग्रिगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनातस्तमो भेदी ऋगयजुहुषामुपारगः। घनवृष्टिरपामित्रो विद्यन्विथिपवङ्गमः। आपतिमण्डलीमित्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रह ताराणा मधीपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते। नमः पूर्वाय गिरये पश्चिमायाद्रिये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जय भद्राय हर्षव्याय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमो उग्राय वीराय सारंगाय नमो नमः। नमो पद्म प्रबोधाय मार्तंडाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे। भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नघाय देवाय ज्योतिसाम्पतये नमः। तृप्तचामीकराभाय वहन्ये विश्वकर्मणे। नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाश्यत्येष वैभूतं तदेव सृजति प्रभुः। पायत्येष तत्येष वर्षत्येष गभस्तभिः। एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः। एष एवाग्रिहोत्रं च फलं चैवाग्रिहोत्रिणां। वेदास्य कृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत् सुकृच्छेषु कान्तारेषु भयेषु च। कृतयन् पुरुषः कश्चिन् नावसीदति राघवः।
पूज्यश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वा तदागतस्यो जगाम च यथागतम्। एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामाश सुप्रीतो राघवः प्रियतात्मवान्। आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षं वाप्तवान्। तिराचम्य सुचिरभूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। ततो युद्ध परिश्रान्तं समरे चिन्तयास्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैश्च समागम्य दुष्टुमभ्यागतो रणम्। उपागम्य ब्रवीद्रामं गस्त्यो भगवान् ऋषिः। रामनाम महाबाहो शृणु गुह्यं सनातनं। येन सर्वा नरिन्वस् समरे विजयिष्यसि। आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनं। जयावहं जपे नित्यं शय्ययं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपाप प्रणाशनं। चिंता शोक प्रशमन मायुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं। पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको होश तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो हपांपतिः। पितरो वसवः साध्या हास्विनो मरुतो मनुः। वायुर्वहिन् प्रजाप्राण ऋतो कर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्व सहस्रार्ची सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड अंशुमान्। हिरण्यगर्भः शशिर्स्तप्नो भास्करो रविः। अग्रिगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनातस्तमो भेदि ऋगयजुहुषामुपारगः। घनवृष्टिरपामित्रो विद्यन्विथिपवङ्गमः। आपतिमण्डलीमित्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रह ताराणा मधीपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते। नमः पूर्वाय गिरये पश्चिमायाद्रिये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जय भद्राय हर्षव्याय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमो उग्राय वीराय सारंगाय नमो नमः। नमो पद्म प्रबोधाय मार्तंडाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे। भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नघाय देवाय ज्योतिसांपतये नमः। तृप्तचामीकराभाय वहन्ये विश्वकर्मणे। नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाश्यत्येष वैभूतं तदेव सृजति प्रभुः। पायत्येष तत्येष वर्षत्येष गभस्तभिः। एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः। एष एवाग्रिहोत्रं च फलं चैवाग्रिहोत्रिणां। वेदास्य कृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत् सुकृच्छेषु
कांतारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूज्यश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एव मुक्त्वा तदागतस्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामाश सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षं वाप्तवान् तिराचम्य सुचिरभूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् ततो युद्ध परिश्रान्तं समरे चिन्तयास्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दुष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामं गस्त्यो भगवान् ऋषिः रामनाम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरिन्वस् समरे विजयश्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं शय्ययं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन् मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको होश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो हपाम्पतिः पितरो वसवः साध्या हास्विनो मरुतो मनुः वायुर्वहिन् प्रजाप्राण ऋतो कर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड अंशुमान् हिरण्यगर्भः शशिर्स्तप्नो भास्करो रविः अग्रिगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनातस्तमो भेदि ऋगयजुहुषामुपारगः घनवृष्टिरपामित्रो विद्यन्विथिपवङ्गमः आपतिमण्डलीमित्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रह ताराणा मधीपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रिये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हर्षव्याय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमो पद्म प्रबोधाय मार्तंडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघाय देवाय ज्योतिसाम्पतये नमः तृप्तचामीकराभाय वहन्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाश्यत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तत्येष वर्षत्येष गभस्तभिः एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः एष एवाग्रिहोत्रं च फलं चैवाग्रिहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च
यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एन मापत सुकृच्छेषु कांतारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूज्यश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एव मुक्त्वा तदागतस्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामाशसु प्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षं वाप्तवान् तिराचम्य सुचिरभूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् ततो युद्ध परिश्रान्तं समरे चिन्तयास्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य दुष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामं गस्त्यो भगवान् ऋषिः रामनाम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरिन्वस् समरे विजयश्यसि आदित्यहृदयं पुण्यं सर्वशत्रु विनाशनं जयावहं जपे नित्यं शय्ययं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन् मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको होश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो हपाम्पतिः पितरो वसवः साध्या हास्विनो मरुतो मनुः वायुर्वहिन् प्रजाप्राण ऋतो कर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड अंशुमान् हिरण्यगर्भः शशिर्स्तप्नो भास्करो रविः अग्रिगर्भोदिते पुत्रः शङ्खः शिशिर्नाशनः व्योमनातस्तमो भेदी ऋगयजुहुषामुपारगः घनवृष्टिरपामित्रो विद्यन्विधिपवङ्गमः आपतिमण्डलीमित्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रह ताराणा मधीपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रिये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हर्षव्याय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमो पद्म प्रबोधाय मार्तंडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघाय देवाय ज्योतिसाम्पतये नमः तृप्तचामीकराभाय वहन्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाश्यत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तत्येष वर्षत्येष गभस्तभिः एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः एष एवाग्रिहोत्रं च
फलम चैवाग्रिहोत्रिणाम वेदाशिकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत सुकृच्छेषु कांतारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूज्यश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एव मुक्त्वा तदागतस्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामाशसु प्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षं वाप्तवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् ततो युद्ध परिश्रान्तं समरे चिन्तयास्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दुष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामं गस्त्यो भगवान् ऋषिः रामनाम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरिन्वस् समरे विजयश्यसि आदित्यहृदयं पुण्यं सर्वशत्रु विनाशनं जयावहं जपे नित्यं शय्ययं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन् मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको होश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो हपांपतिः पितरो वसवः साध्या हास्विनो मरुतो मनुः वायुर्वहिन् प्रजाप्राण ऋतो कर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्तष्टवा मार्तण्ड अंशुमान् हिरण्यगर्भः शशिर्स्तप्नो भास्करो रविः अग्रिगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनातस्तमो भेदि ऋगयजुहुषामुपारगः घनवृष्टिरपामित्रो विद्यन्विथिपवङ्गमः आपतिमण्डलीमित्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रह ताराणा मधीपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रिये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हर्षव्याय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमो पद्म प्रबोधाय मार्तंडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघाय देवाय ज्योतिसांपतये नमः तृप्तचामीकराभाय वहन्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाश्यत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तत्येष वर्षत्येष गभस्तभिः
एस सुप्तेसु जागृति भूतेसु परिनिष्ठितः एस एवाग्रिहोत्रम् च फलम् चैवाग्रिहोत्रिणाम् वेदाश्यकृतवश्चैव क्रतूनाम् फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूज्यश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एव मुक्त्वा तदागतस्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामाश सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षं वाप्तवान् तिराचम्य सुचिरभूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् ततो युद्ध परिश्रान्तं समरे चिन्तयास्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दुष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामं गस्त्यो भगवान् ऋषिः रामनाम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरिन्वस् समरे विजयश्यसि आदित्यहृदयं पुण्यं सर्वशत्रु विनाशनम् जयावहं जपे नित्यं शय्ययं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन् मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको होश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो हपाम्पतिः पितरो वसवः साध्या हास्विनो मरुतो मनुः वायुर्वहिन् प्रजाप्राण ऋतो कर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वु सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्तष्टवा मार्तण्ड अंशुमान् हिरण्यगर्भः शशिर्स्तप्नो भास्करो रविः अग्रिगर्भोदिते पुत्रः शङ्कः शिशिर्नाशनः व्योमनातस्तमो भेदि ऋगयजुहुषामुपारगः घनवृष्टिरपामित्रो विद्यन्विथिपवङ्गमः आपतिमण्डलीमित्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रह ताराणा मधीपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रिये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हर्षव्याय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमो पद्म प्रबोधाय मार्तंडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघाय देवाय ज्योतिसांपतये नमः तृप्तचामीकराभाय वहन्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाश्यत्येष वैभूतं
तदेव सृजति प्रभुः पायत्येष तत्येष वर्षत्येष गभस्तभिः एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः एष एवाग्रिहोत्रं च फलं चैवाग्रिहोत्रिणां वेदाश्चकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः पूज्यश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एव मुक्त्वा तदागतस्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामाश सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षं वाप्तवान् तिराचम्य सुचिरभूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् इति श्री आदित्यहृदयस्तोत्रं सम्पूर्णम्।